Namaste. We, the members of Sanskrit Sangha, heartily welcome you all to the talk by Mahamahopasthaya Durvala Prabhakara Swami. So let us begin the event with the prayer. Shuklam Varadharam Vishnum Shashivaranam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighnaapashantaye Shashrakaram Bhujavashayanam Padmanabham Suresham Vishwadharam Gagana Sadrisham Meghavarnam Shubhamsam Lakshmikhantam Kamaranayanam Yogi Vidyanagamyam Vande Vishnum Bhalavayakaram Sarvalokaikanatham. We are a group of Sanskrit enthusiasts. We regularly connect and learn Sanskritam. So Sanskritam classes are taken by Shankarama usually on Thursdays morning at 7:45 a.m. Currently we are reading Raghuvamsham Dvitiya Sarkam. So coming to the event, now we are very fortunate to have the opportunity to listen to a talk by Mahamahopasthaya Durvala Prabhakara Sharma Swami. He has been inspiring people to converse in Sanskritam since the age of 9. He holds a PhD in comparative study of Atman in Nyaya and Vaisheshika philosophy. He is also actively engaged in teaching children Mahabharata classes, and he also takes Shastra classes like Tarka Shastra. He is an expert in Vedas and other Shastras like Nyaya, Mimamsa and Vedanta. He is also an Ashtavi and Avadhani. So he is about to begin a talk on the topic of Mahabharata Vaisheshika, the specialities of Mahabharata. So I request the speaker to carry on. Do we require the talk to be translated to English, or is everyone comfortable with Sanskrit? Sanskrit is fine. सरल संस्कृतमेव तैः संस्कृतभाषा एव उच्यते यदि आन्ध्रभाषा अपेक्षते सः संस्कृते एव तत् सत्यं न तत् आन्ध्रभाषया अनुवादः अपेक्षते वा इति मम गर्वः अस्ति अहं तस्य महाभारत आन्लैन् क्लास् मध्ये अहम् एका शिष्या न अपेक्षते. Anybody wants translation, you can. Okay. So let us begin the talk. I request the speaker to carry on. योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवण त्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्. या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसां च ऐक्यप्रदानमुद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणम्. रत्नाकराधौतपदां हिमालयगिरिं ब्रह्मराजऋषिरत्नाढ्यां वन्दे भारतमातरम्. वन्दे भारतमातरम्. स्वधाम्ना काण्डेन प्रतिहततमस्काण्डमनिशम् सुधासद्यग्दृग्भ्याम् अनितविनयिच्छात्रनिकरम् मुधा कुर्वत् श्रेष्ठ
प्रतिभटवचो हेतुरहितं निधायान्तर्वन्दे हयवदनरूपं हृदि गुरोः श्रुतिस्मृतिपुराणानामालयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करम् नारायणसमारम्भां व्यासशङ्करमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। यः परमात्मा अस्माकं सकलविधबुद्धिः प्रेरयति, सर्वाणि इन्द्रियाणि प्रवर्तयति, तस्य परमात्मनः श्रेष्ठं तेजः ध्यायन्तः। वयं सर्वेपि वैज्ञानिकाः छात्राः इति अहं मन्ये। अहमपि भवद्भिः सह एकः छात्रः। किन्तु भवताम् अस्माकं च परिचयार्थं कश्चन समयः पूर्वम् अपेक्षितः आसीत्, किन्तु मम यानस्यापि राजमहेन्द्रवरनगरे यानस्यापि दशनिमेषकविलम्बः जातः मम प्राप्तौ। यानचालकः उक्तवान्, वयं प्रतीक्षां न कुर्मः, गच्छतु, भवान् केन मार्गेण गच्छति तथा गच्छतु इति उक्तवान्। किन्तु अत्रापि दशनिमेषकविलम्बः, पञ्चदशनिमेषकविलम्बः अभवत्। इदानीं भवन्तः अपि गच्छतु इत्युक्ते गच्छामि, परिचयं प्राप्नोतु इत्युक्ते परिचयं प्राप्नोमि। तत्रापि पूर्वमेव आगतः स्यां तर्हि किञ्चित् भवताम् अध्ययने परिचयः भवेत्। तथापि किञ्चित् भवतां विषये भवन्तः दर्शनेनैव सहृदयाः दृश्यन्ते। यानचालकवत्, कालचालकवत् गच्छतु, वयं तु न तिष्ठामः इति। कालः यथा गच्छति यानं तथा गच्छति, किन्तु अत्र तु भवन्तः न गतवन्तः, स्थितवन्तः, मामपि न प्रेषितवन्तः, स्थापितवन्तः। अत्यन्तं सहृदयाः, भूमौ एव उपविष्टाः। IISc संस्था इत्युक्ते अहं बहु भयं प्राप्तवान्। तत्र भयं न कृत्वा बहवः भारतीयवेषेणैव सन्ति, एवं भारतीयजीवनपद्धतिमपि अत्र दर्शयन्तः भूमौ उपविश्य श्रोतुम् उत्सुकाः सन्ति भवन्तः। अतः अहमतीव आश्चर्यमपि आनन्दमपि अनुभवामि। इदानीं भवताम् अध्ययनविषये पञ्चशान् अंशान् अहं श्रोतुम् इच्छामि। भवतां प्रथमं परिचयः भवतु इति। अत्र IISc इति विद्यासंस्थायां के अंशाः बोध्यन्ते, भवन्तः अधिगच्छन्ति, प्राप्नुवन्ति, तम् अहं ज्ञातुम् इच्छामि। केचित् आरम्भं कुर्वन्तु। नमो प्रथमं मम भाषा ज्ञायते वा?
सर्वेपि संस्कृतछात्राः। संस्कृत अनुरागिणः सर्वे संस्कृतं जानन्ति इति न, परं सरलसंस्कृतं तु सर्वैः अवगम्यते इति अस्माकम् इच्छा अस्ति। अत्र तु भारतीयविज्ञानसंस्थानम् इति अस्य संस्कृतरीत्या नाम अस्ति, भारतीयविज्ञानसंस्थानम् इति। अत्र तु बहवः डिपार्ट्मेण्ट् विभागाः बहवः सन्ति अत्र, अतः विज्ञानादारभ्य इंजिनियरिंग अपि पाठ्यते, मैनेजमेंट अपि अस्ति, सर्वमत्र अस्ति। प्रायः सर्वे अत्र शोधछात्राः PhD एव कुर्वन्तः सन्ति, बैचलर्स् अपि अस्ति, परम् अति न्यूनाः एव ते। अनन्तरं मास्टर्स् तत् सर्वमस्ति अत्र। अधिकतः सर्वे शोधछात्राः PhD छात्राः एव। वयं तु ये अत्र सम्मिलिताः स्मः सर्वे तु प्रतिविभागं वयं स्मः, परन्तु संस्कृतं प्रतिसप्ताहं संस्कृतकक्षा प्रचलति अत्र। संस्कृतकक्षा इत्युक्ते सम्भाषणशिबिरः वर्षे द्विवारं प्रचलति प्रायः। संस्कृतभारत्या यत् क्रियते तत् ते एव अत्र आगत्य कुर्वन्ति संस्कृतसम्भाषणशिबिरं। प्रतिसप्ताहं तु वयं प्रथमं तु लीलावती किञ्चित् पठितवन्तः, अत्र विज्ञानम् अपि अस्ति इति कृत्वा भास्कराचार्यस्य लीलावती पठितवन्तः। अनन्तरम् इदानीं कालिदासस्य रघुवंशं पठन्तः स्मः। तथैव यत्किञ्चित् अस्माभिः कर्तुं शक्यते, संस्कृतेन सह सम्पर्कं स्थापयितुं शक्यते, तथा यथावति यथाशक्ति प्रयत्नं कुर्वन्तः स्मः। एतदेव अस्माकं परिचयः। शोधनं नाम किं परिशोधनं कुर्वन्ति? मम द्वितीयः प्रश्नः, किं विषये भवतां शोधनं भवति? उदाहरणतः चित्राणि वदन्तु। मम वदामि, एते सर्वे स्वशोधकार्यं वदन्ति। अहं तु कम्प्यूटर् सैन्स्, इदानीं तु यद् कृत्रिमबुद्धिमत्ता इति उच्यते, आर्टिफिशियल् इंटेलिजेन्स् इति, तस्मिन् मध्ये अहं शोधकार्यं कुर्वन् अस्मि। तदेव मया क्रियते। किं विषये? आर्टिफिशियल् इंटेलिजेन्स् इति, कृत्रिमबुद्धिमत्ता इति उच्यते। कृत्रिमबुद्धिमत्ता AI इति सर्वम् उच्यते इदानीं। आर्टिफिशियल् इंटेलिजेन्स्, बुद्धि यदस्ति तदेव कम्प्यूटर् द्वारा इदानीं सर्वं क्रियते। आर्टिफिशियल् इंटेलिजेन्स् नाम बुद्धि शोधनं। सङ्गणके बुद्धिशोधनम् इति नास्ति, अस्माकं बुद्धिवत् सङ्गणकमपि प्रचलेत् इति तदर्थं मेशिन् मध्ये अपि बुद्धिमताः भवन्ति ते अपि। यथा वयं बुद्धिम् उपयुज्महे तथैव सङ्गणकमपि बुद्धिमत् भवेत्। अहम् अत्र जलवायुपरिवर्तनं क्लैमेट् चेञ्ज्। जलवायुविषये किं करोति शोधनं? मान्सून् वर्षा ऋतोः कथं परिवर्तनं भवेत् तथा इदानीन्तनकाले। नमस्ते, अहं प्रथमवर्षीयः छात्रः। अहं भौतिकशास्त्रे शोधनं करोमि। तन्मध्ये किम् अधिकृत्य करणीयः इति चिन्तयन् अस्मि अधुना एव। भौतिकशास्त्रं नाम भौतिकशास्त्रम् इत्युक्ते पञ्चभूतशास्त्रं वा अथवा पृथिवी सम्बन्धी शास्त्रम्? आधुनिकभौतिकशास्त्रं, फिजिक्स् इति उच्यते। biochemistry. जीवशास्त्र, बायोलॉजी, केमिस्ट्री, तयोर्मध्ये जीवशास्त्रं, रसायनशास्त्रं। अहं रसायनशास्त्रे
भौतिकरसायनशास्त्रे भौतिकं वेद भौतिकं रसायनं रसायनं। फिजिक्स् केमिस्ट्री तत्र फिजिकल केमिस्ट्री నమస్కారం నా పేరు శాంతి నేను ఫిజిక్స్ డిపార్ట్మెంట్ నేను ఇక్కడ ఫిజిక్స్ సంబంధించిందంటారు సార్ फिजिक्स क्वांटम टेक्नोलॉजी मध्ये शोधनं करोमि इदानीं किं क्वांटम इन्फर्मेशन टेक्नोलॉजी इति क्वांटम इंफॉर्मेशन थियरी क्वांटम इंटरनेट नाम क्वांटम इन्फर्मेशन नाम कथं वर्तते अतिसूक्ष्मविषये एव इति वक्तुं शक्यते परन्तु अणुविषय अणुविषये अणूनाम् उपयोगं कथं कर्तव्यम् अस्माकम् अभिवृद्ध्यर्थम् इति अणोरपि सूक्ष्मतरः परमाणु परमाणु शोधनं నమస్కారం నేను బ్యాచిలర్ ఆఫ్ సైన్స్ చేస్తున్నాను సెకండ్ ఇయర్ బిఎస్సి దాంట్లో మ్యాథ్స్ ఫిజిక్స్ కెమిస్ట్రీ మెటీరియల్ సైన్స్ చేస్తున్నాను నెక్స్ట్ సెమిస్టర్లో ఏదో ఒకటి చూస్ చేసుకోవాలి लौडर keep it close and loud speak यत्र न श्रूयते भवान् ah अनुवादकः भवति किमुक्तवान् सः द्वितीयवर्षछात्रः इदानीमेव प्रविष्टः ब्याचलर्स् मध्ये अतः सर्वमस्ति तस्य पठने शोधनमिदानीं नारब्धम् Namaskaram, Mहोदय. I work on engines and or any IC engines related. इंजिन् नाम अस्माकं सर्वेषु यानेषु अस्ति खलु इंजन् इंजिन् वाहन यन्त्रं वाहनयानं चालकयन्त्रस्य तत्र शोधनम् Namaskaram. I work in robotics. यंत्र रोबोट रोबोट् सर्वेपि भिन्नभिन्नविषयाः निखिलेश तत्र उपविष्टा माता वा पुत्री वा This year, the introduction, what we interview. And housewife. गृहिणी गृहिणी माता तु गृहिणी अस्माकं नित्यभारतं श्रोति भवन्तः शिष्या अपि आन्लैन् मध्ये तदेव सः एव उक्तवान् नित्यभारतश्रोत्री मम शोधनविषयम् अस्ति है स्पीड् एरोडैनमिक्स् अतिवेग वायुसञ्चालनं वायुसत्ता अतिवेग वायुसञ्चालन क्षेत्रे वेगवायुः वायुविषये परिशोधनं भूयाञ्चनमस्ति मनोजस्मा इति अहं यान्त्रिकविभागे शोधकार्यं कुर्वन्नस्मि जलशास्त्रे विशिष्य जलशास्त्रे कुर्वन्नस्मि फ्लूइड् मेकानिक्स् जलशास्त्रे पुनः अनुवादः जलशास्त्रं जलशास्त्रं बैंक मध्ये उद्योगं करोमि अत्रैव बेङ्गलूरु बेङ्गलूरु मध्ये बेङ्गलूरु उद्योगं संस्कृताभिमानी यजुर्वेदविद्यार्थिः अपि संहितासम्पूर्णमहोदय किल अहं गृहिणी MA अपि नमस्कारः अहम् अस्माकं संस्था अस्ति तत् चालयन् अस्ति कस्य इन्फर्मेशन् टेक्नालजि कम्पनी अस्ति संस्था अस्ति IT प्राक् अत्र छात्राः अपि आयकर ऐ
मम नाम वन्दना अहं संस्कृतछात्रा एव अत्र न इदानीं सुरसरस्वती सभायाः मध्ये परीक्षार्थं पठन् अस्मि अहं MSc मनश्शास्त्रे सैकालजि MSc सैकालजि कृतवती महोदय My name is Gordon Nehru. I am working as a project associate staff at the Ethical Engineering Department. Electrical engineering. Electrical engineering. नमस्कारः मम नाम सन्दिग्धः इति अहं रोबोटिक्स् मध्ये PhD करोमि रोबोटिक्स् एकः अन्यः प्रश्नः भवतः संस्कृतसङ्घः एकः निर्मितः भवति सर्वम् इति नाम भवद्भिः कृतं वा भवनस्य नाम सर्वं वा भवनस्य नाम सर्वमिति पूर्वमेव अस्माकं संस्कृतकक्षाः अन्यत्र प्रचलति छात्रावासे एव प्रचलति तत् सर्वमिति नैव स्थापितम् एवम् अत्र विविध इतरभवनानां नामानि सन्ति वा सन्ति छात्रावासानां नाम तु पूर्वं सम्यक् स्थापितं नक्षत्राणां नाम स्थापितम् अश्विनी भरणी रोहिणी कृत्तिका इति अनन्तरं तु केवलम् आर्वाक् यस्वाक् इत्वाक् अस्तु भवताम् आङ्ग्लभाषामाध्यमेन परिशोधनं क्रियते संस्कृतरीत्या कार्यक्रमाः क्रियन्ते इतः पूर्वं के कार्यक्रमाः कृताः संस्कृतविषये नमस्कारः अत्र संस्कृतभारतीतः किञ्चित् शिबिराणि चालितवन्तः अस्माभिः अनन्तरं प्रतिमासे स्पीकर्स् स्वीकृत्य अत्र टाक्स् चालितवन्तः संस्कृतसङ्घस्य संस्कृतसङ्घतः अथवा प्रतिवासरे शङ्करमण एव अत्र आगत्य रघुवंशं पाठयति नाम अहमेव पाठयामि पूर्वतनकाले सः लीलावती विद्यार्थी एव अपि च अध्यापकः इत्युक्ते तेषां साकम् अहमपि छात्रः तथैव संस्कृतप्रीत्या भवान् पाठयति पूर्वं किञ्चित् अधीत्य भवान् पाठयति पूर्वतनकाले सः लीलावती पुस्तकं स्वीकृत्य पाठयति स्म इदानीं गणितशास्त्रं कः पाठितवान् सः एव लीलावत्यां किञ्चित् ईक्वेशन्स् अल्जिब्रा आगत्य अनन्तरं वयं रघुवंशं पठामः इति स्वीकृतवन्तः इदानीं रघुवंशे प्रथमसर्गः समाप्तितम् अनन्तरं द्वितीयसर्गे स्मः इदानीं महाभारतस्य विशेषान् पठितुं ज्ञातुम् इच्छन्ति महाभारते किमर्थं प्रीतिः अभवत् इति एकः प्रश्नः अन्यः समाधानः मम तु धर्मजिज्ञासा वर्तते धर्मजिज्ञासार्थं
महाभारतं कथम् उपयुज्यते इति भवताम् उद्देशः। वैज्ञानिकानां धर्मस्य विषये चिन्तनं भवति वा इति एकः प्रश्नः। वैज्ञानिकाः साधारणतया आधुनिककाले निरीश्वरत्ववादिनः केचन वैज्ञानिकाः भवन्ति, केचन वैज्ञानिकाः यथा तथा स्थितिबोधकाः भवन्ति, केचन वैज्ञानिकाः अत्यन्तम् आस्तिकाः भवन्ति। भवतां दर्शनेन आस्तिकत्वं दृश्यते, किन्तु अहं ज्ञातुम् इच्छामि विज्ञानस्य एवं तत्त्वस्य च सम्बन्धः अस्ति वा इति अहम् एकं प्रश्नं कर्तुम् इच्छामि। अवश्यमस्ति। अस्ति। तर्हि धर्मस्य विज्ञानः अपि सत्यशोधने एव अस्ति। लौकिकसत्यशोधने तत्त्व तु तदपि सत्यमेव शोधनं न सत्यं इदमित्थम् इति निश्चयेन पठति। पूर्वं महाभारतं वयं पठितवन्तः इति कति जनाः सन्ति? पठितवन्तो वा महाभारतं? न पठितवन्तः। किञ्चित् सर्वे तु कथां रघुवंशस्य पाठस्य भवान् पाठयति खलु, भवन्तः सर्वे शृण्वन्ति। एकः सर्गः अभवत् वा सर्गद्वयम् अभवत्? प्रथमः सर्गः अभवत्, इदानीं द्वितीयम् आरब्धम्। कति श्लोकाः अभवन्? पञ्चविंशतिः श्लोकाः, द्वितीयसर्गे श्लोकाः। अस्तु, बहु सन्तोषः। अहं भारतीयपरिशोधकान् पश्यामि, यतः सर्वेपि देशसम्बन्धी विषये, भारतदेशसम्बन्धी विषये निष्ठावन्तः, एवं महाभारतविषये अपि निष्ठावन्तः। अतः एव एतत् पुस्तकम् एकमानीतवान्। एतादृशपुस्तकानि 5 वा 6 वा सन्ति भागाः भारतस्य। गीतामुद्रणशालायाम् एते ग्रन्थाः लभ्यन्ते। महाभारतस्य एकः श्लोकः, एकः भागः। भवतां लक्ष्यम् अनुसृत्य अहमिदानीं किञ्चित् परिचयेन भवतां किं लक्ष्यमस्ति, किं वा जिज्ञासा अस्ति इति किञ्चित् ज्ञातुम् अहं शक्तः। मम विषयेपि किञ्चित् परिचयं करोमि। अहं जन्मना त्रिलिङ्गाणीयः। सः उक्तवान् स्यात्, ममैव भ्रातुः पौत्रः त्रिविक्रमः। अहं रामायणपेट अभिजनः। इन्दूरु इत्यत्र निजामाबाद् इति वदन्ति, तत्र एवं भाग्यनगरे हैदराबाद् इत्यत्र च अहम् अधीतवान्। BA OL इति वदन्ति, ओरियेण्टल् लर्निङ्ग्, प्राचीनशास्त्राध्ययनं कृतवान्। अनन्तरं दर्शनशास्त्राध्ययनं कृत्वा आचार्यपरीक्षां त्याज्य न्यायवैशेषिकयोः आत्मतत्त्वसमीक्षणम् इति विषये अहमपि शोधनं कृतवान्। संस्कृतभाषाप्रचारकः अपि अस्मि। संस्कृतभारत्याः भवन्तः तु संस्कृतभारतीकार्यकर्तॄणां कृते मम आगमनं सूचितवन्तो वा? सूचितवन्तो वा न वा? किन्तु अहं दक्षिणमध्यक्षेत्रस्य अहम् अध्यक्षः अस्मि। कर्नाटकस्य
एवं तेलंगाना आंध्रयोश्च संस्कृतभारत्याः अहम् अध्यक्षः। अतः भवन्तः आहूय उत्तमं कार्यं कृतवन्तः। संस्कृतभारती द्वारा एकवारं वा द्विवारं वा अहम् आहूतः। इदानीं भवन्तः जिज्ञासया माम् आहूतवन्तः इति मां धन्यं मन्ये। एवं आंध्र विश्वविद्यालय तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयः इदानीं वर्तते, केन्द्रीय संस्कृत विश्वविद्यालयः। तद्वारा महामहोपाध्यायत्वं प्राप्तवान् पूर्वम् इति मम परिचयः। महामहोपाध्यायः इत्युक्ते महान्तः उपाध्यायाः यस्य भवन्ति सः महामहोपाध्यायः। अहमपि भवद्वत् जिज्ञासु एव, सर्वदापि श्रोतुमिच्छामि, सर्वदापि वक्तुमिच्छामि। स्वाध्यायप्रवचने एव इति नाको मौद्गल्यः। मौद्गल्यः महर्षिः वदति, तपः नाम किम् इति चर्चा आगता। तपः नाम किम्? के तत्र तप इति तपो नित्यः पौरुषष्टि, तप एव तपः इति उक्तवान्। तपः ओम सोम इति तपः इति एकः उक्तवान्। ओम इति शब्द एव तपः इति कश्चन उक्तवान्। एवमेव चर्चा जाता। तत्र मौद्गल्यः नाकः इति सः उक्तवान्, स्वाध्यायप्रवचने एव तपः। तपः इत्युक्ते अध्ययनम् अध्यापनम्, अवगमनं प्रतिबोधनं। वयम् अवगच्छामः, अन्येषां कृते प्रबोधयामः, एतदेव तपः। अन्यानि सर्वाणि स्वार्थपराणि तपांसि भवन्ति, एतदेकमेव परार्थपरं तपः। परार्थं तपः। परार्थे तपसि स्वार्थः अपि सिद्ध्यति। परार्थं तपः इत्युक्ते अहं यत् जानामि तत् अन्येषां कृते ज्ञापयामि। अहं यत् जानामि, यद् अनुभवामि, मम अनुभवः अन्येषां भवति। अवगम्यते वा भाषा? मम अनुभवः अन्येषां भवतु। अन्येषाम् अनुभवम् अनुसृत्य अनधिगतम् अहं स्वीकरोमि। मत्तः अनधिगतं श्रोतारः स्वीकुर्वन्ति। अतः निरन्तरम् अध्ययनम् अध्यापनम् एव कर्तव्यम्। अतः अत्र भवन्तः अपि एतत् तपः कुर्वन्ति। शोधनम् इत्युक्ते अवगमनम्। परिशोधनं कुर्वन्ति भवन्तः। परितः शोधनम् अन्विष्टं लिखित्वा स्थापयन्ति, अन्विष्टं दर्शयन्ति, अन्यैः अन्विष्टं पश्यन्ति, गुणान् दोषान् अपि परिशीलयन्ति। स्वस्मिन् दोषः अस्ति तर्हि निवारयन्ति, परस्मिन् दोषः अस्ति चेत् निवारयन्ति, स्वस्मिन् गुणः अस्ति तर्हि अन्येषाम् उपयोगाय भवति, परस्मिन् गुणः अस्ति तर्हि वयं स्वीकुर्मः। एतत् कार्यं परिशोधनम्। आधुनिककाले परिशोधनम् इत्युच्यते, एतत् परिशोधनम्। एतादृशं परिशोधनं भवन्तः कुर्वन्ति, वयमपि तदेव कुर्मः। अस्माकं पूर्वे ऋषयः अपि तदेव कृतवन्तः। एकः मन्त्रः वर्तते, देवीं वाचमजनयन्त देवाः। परिशोधनविषयेषु
भवतां सर्वेषां भिन्नभिन्नपरिशोधनानि जातानि। तत्र भिन्नभिन्नपरिशोधनानि जातानि, तेषु अस्माकमपि एकं परिशोधनं। यदि संस्कृतस्य अध्ययनं क्रियते नित्यपरिशोधनं कर्तुं शक्यते। संस्कृताध्ययनं कृत्वा वयं यत्किञ्चित् किं कुर्मः, इदानीं भवन्तः सर्वेपि इतरशास्त्रानुसारेण पूर्ववैज्ञानिकानां चिन्तनं स्वीकृत्य स्वचिन्तनमपि तत्र किञ्चित् योजयित्वा परिशोधनं कुर्वन्ति। तत्र पूर्ववैज्ञानिकाः द्विविधाः भवन्ति। आधुनिकाः वैज्ञानिकाः, पूर्वतनाः वैज्ञानिकाः। पूर्वतनाः कालान्तरे प्राचीनाः भवन्ति, आधुनिकाः अपि कालान्तरे प्राचीनाः भवन्ति। पूर्वतनाः वैज्ञानिकाः तत्काले आधुनिकाः, अनन्तरकाले प्राचीनाः भवन्ति। एवम् अस्माकं ज्ञानमपि एवमेव भवति। ज्ञानम् इत्युक्ते ज्ञानं सर्वदा नूतनस्य बालकस्य ज्ञानम् आश्चर्यकरं भवति। बालकः जन्म प्राप्नोति, सः एकं विषयं पश्यति, सर्वमपि अद्भुतं पश्यति सः। अतः सर्वमपि अद्भुतमस्ति, अभूतम् अहं कदापि न दृष्टवान्, कदापि न दृष्टवान्, न श्रुतवान् इति सः चिन्तयति। एवम् अद्भुतम्, अभूतचिन्तनम्, अभूतकल्पनम्, अभूतम् आलोचनम् एव भवन्तः परिशोधनमिति चिन्तयन्ति इदानीम्। अन्यैः अकृतं कार्यम् अहं पश्यामि, अन्यैः अकृतं दर्शनम् अहं करोमि, अन्यैः अश्रुतं विषयम् अहं प्रतिपादयामि, अन्यैः असाधितम् अंशम् अहं साधयामि इति भवतां सर्वेषामपि एकः उत्साहकरः विषयः। सत्यम्। अत्र कोऽपि क्लेशः अस्ति न? परिशोधनं नाम किम् इति वयं प्रथमं परिशोधनं कुर्मः। परिशोधनं नाम अस्माकम् अबोधितं ज्ञानम्, अननुभूतं ज्ञानं वयं कल्पयितुं, सम्पादयितुं, लोके प्रतिपादयितुं प्रयत्नं कुर्मः। अतः वयं सर्वेपि तादृशं कुर्मः। बालकाः यथा, शिशवः यथा अभूतं पश्यन्ति, सामान्यवृद्धमपि दृष्ट्वा अहो इति वदति। तस्य तावत् शोधनं, तस्य नूतन अनुभूतिः भवति। अस्माकं तु सामान्यवृक्षविशेषाः अत्र सन्ति। सूर्यप्रभातं, सूर्योदयः जातः, अति उत्तमः अस्ति इति आनन्दम् अनुभवामः, अस्मयः भवति। एतत् यद्यत् अस्ति तस्य सर्वस्यापि यद्यदस्ति तस्य सर्वस्यापि परिचयेन, अनुभवेन प्राचीनता, अननुभवेन नवीनता, अनुभवेन प्राचीनता। विवाहादिविषयाः अपि एवमेव। विवाहः न जातः, विवाहः अनन्तरं विवाहः भवति, विवाहः समाप्तः भवति, अनन्तरं पुत्राः पुत्र्याः उत्पन्नाः भवन्ति, तदनन्तरम् एवमेव वा एवमेव वा इति एवं चिन्त्यते। एवं रीत्या सर्वत्रापि लोके अननुभूतम् आश्चर्यकरं विषयं वयं साधयितुम् इच्छामः, किन्तु
अननुभूतं किमपि नास्ति इति परिचितजनाः अन्ते निर्णयं कुर्वन्ति। किमपि आश्चर्यं किमपि नास्ति, सहजम्। एतत् सर्वं सहजम्। सहजमिति कृत्वा नूतनमिति कृत्वा एतत् यन्त्रं निर्मितम्। एतादृशयन्त्राणि न आसन् पूर्वम्, ऋषीणां यन्त्राणि नासन्। किन्तु एकः महोदयः अत्र अहं प्राणं यन्त्रमपि प्राणी कर्तुम् इच्छामि इति एकः शोधनं दत्तम्। जडमपि चेतनं कर्तुम् इच्छामि। सङ्गणकं मनुष्यबुद्धिमत् भवेत् इति एकः शोधनं करोति। तर्हि मनुष्यः किमर्थः? पुनः तदानीं पुनः प्रश्नः भवति, अहं चेतनावतः जडान् करोमि इति एकः प्रयत्नं करोति। ये चेतनाः सन्ति ते सर्वेपि जडाः भवेयुः। जडान् वयं चेतनान् कुर्मः तर्हि चेतनान् जडान् कुर्मः इति इदानीं जातः अर्थं चेतनाः जनाः जडाः जाताः। इतोपि परिशोधनं कृत्वा वयं निश्चैतन्यं प्राप्तुं साधनं कर्तुं शक्नुमः। एतावता बहु उत्तमम्। अपि च जलवायोः परीक्षां केचन कुर्वन्ति। जलस्य वायोश्च सम्बन्धः कथं भवति इति। तत् प्रारम्भे बहु आलोचनामयविषयः भवति। जलं नाम कथं, पूर्वे किमुक्तवन्तः इति वयं परिशोधनं कुर्मः। एतत् किम् अन्ये किमुक्तवन्तः, जलं नाम किम्। पाश्चात्यानाम् आलोचनम् एकविधं वर्तते, अस्माकं ऋषीणां वैज्ञानिकानाम् आलोचनम् एकविधं वर्तते। ऋषयः रसतः जलम् उत्पन्नम् इति वदन्ति। केचन ऋषयः जलात् रसः उत्पन्नः इति वदन्ति। जलात् रसः उत्पन्नो वा रसतः जलम् उत्पन्नं वा इति एकः सन्देहः। इदानीमपि तथैव भवति, परिशोधनं न समाप्तम्। अतः भवान् जलस्य विषये वायोश्च विषये परिशोधनं कर्तुं शक्नोति। अतः वायुतः एव जलम् आगतम् इत्यपि केचन वदन्ति। कथं वायुतः जलम् इति परिशोधनं कुर्वन्ति। एवं अग्निविषये परिशोधकाः न लब्धाः, भूमिविषये परिशोधकाः न लब्धाः। अत्र यन्त्रविषये इत्युक्ते यन्त्रं नाम भूमिरेव, अतः भूभागे एव सः। अस्तु, आकाशविषये परिशोधनं न। अस्माकम् उपनिषत् एकं वाक्यं वदति, तस्माद्वा एतस्मात् आत्मनः आकाशः सम्भूतः, आकाशात् वायु, वायुरग्निः, अग्नेरापः, अद्य पृथिवी, पृथिव्या ओषधयः, ओषधीभ्योऽन्नम्, अन्नात् पुरुषः इति। एवं रीत्या आकाशमपि एकं वस्तु। आकाशं नित्यं वा परमात्मा नित्यः वा इति तत्र चर्चा जायते। इदानीमपि वेदान्तशास्त्रज्ञाः तद्विषये परिशोधनं तेपि कुर्वन्ति। परिशोधनम् इत्युक्ते नूतनानां कृते अवगमनम्, अवबोधनम्। पूर्वजनानां विषये वयम् अवगाहनं प्राप्नुमः, अन्येषां कृते वयं प्रबोधनं कुर्मः। अवगम्यते? अतः कदाचित् न ज्ञायते प्रश्नान् कुर्वन्ति, चिन्तनं न कुर्वन्ति, चिन्तामपि न कुर्वन्ति। अतः निस्सङ्कोचं पृच्छन्ति। एवं परिशोधनम् इत्युक्ते निरन्तरतत्त्व अन्वेषणम्। तस्य तद्भावः तत्त्वम्, अतस्य अतद्भावः तत्त्वम्। तत्त्वं द्विविधं भवति। तत्त्वमिति यत् वस्तुनः तत्त्वं वा
एकस्य विषयस्य तत्त्वं वा पञ्चभूतानां तत्त्वं वा देहस्य तत्त्वं वा इन्द्रियाणां तत्त्वं वा एतत् सर्वं बहु परिशोधनीयमस्ति। परिशोधनम् इत्युक्ते स्वयं प्रथमम् अवगमनं। वयम् अनवगत्यैव सर्वाणि कार्याणि कुर्मः। अनवगत्यैव यन्त्राणां प्रयोगं कुर्मः। अनवगत्यैव किमर्थम् अनवगत्य यन्त्राणां परिशोधनं कुर्मः इत्युक्ते अभ्यासः जातः। यन्त्राणां प्रयोगं वयं जानीमः। यन्त्रं चेतनं भवति, गणनं करोतु इति वयं वदामः, गणनं करोति। छायाचित्रं स्वीकरोतु इत्युक्ते आं स्वीकरोमि इति वदति। एतत् सर्वं कथमत्र निक्षिप्तं न ज्ञायते। शब्दः कुत्र अस्ति? भवन्तः परिशोधनं कृतवन्तः। शब्दः कुत्र अस्ति? वायोः अस्ति वा? वायोः इतरे अस्ति वा? आकाशः, आकाशे शब्दगुणकम् आकाशम् इति अस्माकं पूर्वजनाः उक्तवन्तः। आकाशे न वायौ नास्ति, वायुना न गच्छति शब्दः, न आगच्छति शब्दः। शब्दः सृज्यते, शब्दः उत्पन्नः। शब्दः स्वशब्दं परितः स्थापयति। एकः शब्दः जायते, मुखे जायते शब्दः। शब्दः इत्युक्ते ध्वनिर्वा शब्दः भिन्नः? ध्वनिरेव वा? कंपन। शब्दः इत्युक्ते कंपनं। कंपनस्य कारणतः ध्वनिर्भवति वा? कंपनमेव ध्वनिर्वा? इत्यपि शोधनं करणीयम्। अतः शब्दः केवलं कंपनम् एषः शब्दः कंपनं भवति। एषः शब्दः कंपनेन जायते। करतालध्वनिः कंपनं न। कंपनं इति एवं वयं निरन्तरम् आलोचनं कुर्मः। अतः निर्णयं कमपि स्वीकरोतु भवान्। कंपनमिति कृत्वा एकं शास्त्रं रचयतु, चिन्ता नास्ति। कंपनजनितः शब्दः इति कृत्वा एकं परिशोधनं करोतु। करतालध्वनि करयोः चलनेन शब्दः जातः इति एकं परिशोधनं करोतु, चिन्ता नास्ति। किन्तु निरन्तरं शोधनं तु कर्तव्यमेव। कः शब्दः इति ज्ञातव्यम्। ज्ञात्वा अनन्तरं किं कुर्मः? सः अपि एकः प्रश्नः। एवं शब्दविषये, स्पर्शविषये, रूपविषये, गन्धविषये, एवं रसविषये अपि शोधनं कर्तव्यम्। शब्दविषये परिशोधनं कृत्वा अत्र शब्दं बद्धवन्तः। कंपनं बन्धुं शक्नुमः। अतः कंपनं शब्दो वा कंपनजन्य विशेषः कोऽपि शब्दः। शब्दः श्रूयमाणः वा शब्दः उच्यमानः वा शब्दः ध्वनिरूपः वा शब्दः जडः वा चेतनो वा कः शब्दः इत्येवं निरन्तरं चिन्तनं करणीयं भवति। शब्दः अपि चतुर्विधः अस्ति इति वदति। पराशब्दः, पश्यन्ति शब्दः, मध्यमा शब्दः, वैखरी शब्दः इति चतुर्विधः शब्दः। पराशब्दः परब्रह्म भवति। सर्वं खल्विदं ब्रह्म इति वदामः। सर्वं खल्विदं ब्रह्म। एतद् ब्रह्म
जलं ब्रह्म, अग्निर्ब्रह्म, सर्वं ब्रह्म, सर्वमिदं ब्रह्म। ब्रह्म नाम किम्? पुनः आलोचनं करणीयं भवति। ब्रह्म इत्युक्ते यत् सर्वत्रापि व्याप्तं तद् ब्रह्म। अणुष्वपि तिष्ठति, महत्स्वपि तिष्ठति। अणोरणीयान् महतो महीयान् आत्मास्य जन्तो निहितो गुहायाम् इति वर्तते। अतः शब्दः अपि तथैव। कः शब्दः? श्रूयमाण एव शब्दो वा न श्रूयमाणोऽपि शब्दो वा? भावः शब्दो वा? भावः शब्दः न भवति। भावः इत्युक्ते स्वाभिप्रायः। अभिप्रायः नाम कः? मम अभिप्रायः इति वदामि। कः अभिप्रायः? का इच्छा इत्यपि अस्माभिः शोधनं कर्तव्यम्। अतः शोधनविषयचिन्तनं कर्तुं भवतां बहवः विषयाः संस्कृते लभ्यन्ते इत्येतदर्थम् अहम् उदाहरणत्वेन कांश्चन विषयान् अहम् उक्तवान्। एते सर्वेपि कुत्र सन्ति इति उक्ते अत्र महाभारते एतेषु सर्वेषु विषयेषु पूर्वमेव परिशोधनमस्ति। इदानीमेव परिशोधनं करणीयम् इति न, शुद्धं परिशुद्धमेव। किन्तु यथा परिचितानां परिशुद्धम्, अपरिचितानाम् अद्भुतम्। अपरिचितवतां जनानाम् अद्भुतं भवति, परिचितवतां जनानां सहजं भवति। सहजमिति वयम् आलोचयामः तर्हि अस्माकं पूर्वपरिचयः जातः इत्यर्थः। अस्माकम् आश्चर्यं भवति चेत् अननुभूतः विषयः इदं प्रथमतया शृणुमः इत्यर्थः। एवं रीत्या निरन्तरं मनुष्यः एव चिन्तनं करोति। चिन्तनं कृत्वा मनुष्यः पूर्वेषां वचनमपि स्मर्तुं शक्नोति। स्मरणमिति एकम् आयुधं वर्तते मनुष्यस्य। इदानीमपि पशुपक्षिकृमिकीटकादीनां नास्ति तादृशम् आयुधम्। कांश्चन विषयान् स्मरन्ति। मम बाल्याकाले इति जानन्ति पशुपक्षिकृमिकीटकादयः। मम वासः कः इति जानन्ति। मम पुत्राः के न पुत्राः के इति किञ्चित् कालपर्यन्तं जानन्ति। तदनन्तरं त्यजन्ति। मम पुत्राः वा मम पौत्राः मम सम्बन्धो नास्ति इति चिन्तयन्ति। एवं मनुष्याणामेव पूर्वेषां चिन्तनं रक्षितुं शक्यते। मनुष्याः एव शब्दं रक्षन्ति। कुत्र रक्षन्ति? आधुनिककाले कुत्र रक्षन्ति? भवताम् इदानीं मम वाक्यानि सर्वाणि कुत्र रक्षितानि? सङ्गणके अत्र यन्त्रे वा एतत् स्फोटयामि तर्हि अत्र लभ्यन्ते वा मम शब्दाः? किन्तु रक्ष्यन्ते। एतद् उपकरणं वा मुख्यं, शब्दः मुख्यः इत्यपि शोधनं कर्तव्यम्। शब्दः मुख्यः वा शब्द उपकरणं मुख्यं वा? इदानीं मन्यते अस्माभिः उपकरणम् अस्ति चेदेव इदानीं ज्ञातुं शक्नुमः। एतादृश उपकरणानि न सन्ति तर्हि आधुनिककाले पठनमेव न भवति। पूर्वकाले जनाः कथं तेषां परिशोधनबुद्धिः नासीत् वा? आसीत्। तेषामपि आसीत्। कुत्र रक्षितवन्तः? स्वमेधायामेव रक्षितवन्तः। एकं ग्रन्थं न, शतग्रन्थान् रक्षितवन्तः।
सहस्रग्रन्थान् रक्षितवन्तः इतरकार्याणि न चिन्तितवन्तः रक्षणमेव रक्षणं रक्षणमेव रक्षणम् एवं वेदान् रक्षितवन्तः शास्त्राणि रक्षितवन्तः कुत्र रक्षितवन्तः इदानीं वयं कण्ठस्थं कर्तुं न शक्नुमः अत्र अस्ति खलु अहं पठितः एतत् सङ्गणकयुक्तं चलवाणीयन्त्रम् अस्ति चेत् अहं संस्कृतज्ञः अहं पण्डितः पूर्वकाले कोशवान् आचार्यः इत्यासीत् कोशवान् आचार्यः इत्युक्ते यस्य गृहे अधिकग्रन्थाः इदानीमपि न्यायवादिनां गृहेषु बहवः ग्रन्थाः भवन्ति ते ग्रन्थाः कदापि न स्पृश्यन्ते किमपि न कुर्वन्ति केवलं सन्ति इति अहं कोशवान् अहम् आचार्यः कदाचित् संशयः भवति तत्र अस्ति इति कोऽपि वदति तर्हि तत्र गत्वा किञ्चित् दृष्ट्वा तत्र अयं निर्णयः अभवत् एतादृशनिर्णयानुसारेण अहं पुनः अपि एतत् साधयितुं शक्नोमि एतस्य मम धातु मम पोषकस्य कृते मम पोषकः यजमानः क्लैण्ट् इति शब्देन उच्यते मम पोषकस्य कृते किञ्चित् साहाय्यं करोमि इति अन्विष्यति वदति एवमेव पण्डिताः महाभारतं रामायणं भागवतम् एवं वेदान् शास्त्राणि इतिहासान् अपि रचितवन्तः तत्पूर्वं पुस्तकमेव नास्ति ग्रन्थः एव नास्ति पत्रमेव नास्ति तदानीं किमपि कार्यं न जातं वा जातं तदानीमपि चतुरः वेदानपि अधीतवन्तः अध्ययनमेव अद्य एषः विषयः अस्माभिः श्रुतः कण्ठस्थ एव पुनः लेखनम् इति किमपि नास्ति श्रुतवान् इत्युक्ते ज्ञातवान् ज्ञातवान् इत्युक्ते स्मृतवान् स्मृतवान् इत्युक्ते सर्वज्ञः एवम् अतः एतादृश उपकरणानां निर्माणम् इति एकं कार्यं नूतनं जायमानं वर्तते किन्तु उपकरणानि अपि बहूनि नष्टानि इदमिदानीमेव 30 वर्षेषु एव उपकरणानि नष्टानि पूर्वोपकरणानि नष्टानि नूतनोपकरणानि आगतानि ग्राम् फोन् इत्येवं रिकार्डर् आसीत् तद् नष्टं तदनन्तरं किमपि अन्यत् रील् उपकरणं तदपि नष्टं तदेकं पिच् वा स्विच् वा किमपि वदन्ति तदुपकरणं नष्टम् इदानीं केवलम् अत्र एतत् भवति तत्रापि कर्तुं शक्यते पिच् वा स्विच् वा किमपि अस्ति स्टिक् USB स्टिक् पिच् स्टिक् यत्किञ्चित् स्टिक् तत्र स्यात् इत्युक्ते उपकरणद्वारा यद्यद् लभ्यते तदुपकरणं नष्टं चेदपि विज्ञानं रक्षितुं शक्यते इति एकं रहस्यम् बुद्धौ आगतं विज्ञानं केनापि निवारयितुं न शक्यते बहिर्विद्यमानम् एतद् नष्टं तर्हि तस्य विज्ञानं नष्टं भवति यन्त्रस्य परिशोधनम् इदानीं कर्तव्यं वा इति वयम् आलोचयामः वयं मेधां कृत्रिममेधां सम्पादयामः एतद् विज्ञानवत् भवति वयं जडाः भवामः अत्र अस्ति इति विश्वासेन वयं न पठामः इत्युक्त्वा अत्र न भवति यन्त्राणि नष्टानि कृत्वा अत्रापि न भवति अतः एतादृशः अपि प्रमादः अपि विज्ञाने वर्तते अतः विज्ञानम् अप्रमादं प्रमाणं विज्ञानं साधनीयम् मातापितृगुरूणाम् एकं श्लोकम् अहं रचितवान् पूर्वं मातापितृगुरूणां सद्वचनं पालनं हितम् अप्रमादं हितां वाणीं प्रमाणं संस्कृतं नुमः
इति एकं संस्कृतविषये अहम् अप्रमादा हिता वाणी वाणी नाम वाक् वाक् अप्रमादा प्रमादरहिता वाक् हिता च वाक् एषा न नश्यति एतस्य इदानीमपि यन्त्रे शब्दाः न सन्ति भवन्तः अपि एतेषां रक्षणं कुत्र कुर्वन्ति शब्दानां यत्र अधिकः भारः अस्ति तर्हि श्रूयते वा ज्ञायते वा प्रश्नः कृतः अवगतः एतान् शब्दान् कुत्र रक्षन्ति एतान् ध्वनिं कुत्र रक्षन्ति इति पृच्छामि तत्रैव एकः भागः वर्तते तत् ध्वनिमुद्रणं रक्षितुं शक्यते ध्वनिरूपेण ध्वनिरूपेण नास्ति तत्तु तेजोरूपेण एलेक्ट्रिसिटि रूपेण एव रक्ष्यते तेजोरूपेण तेजोरूपेण इत्येव नाम एकं यन्त्रशाला भवति वा तत्रैव सर्वेपि गच्छन्ति वा तत् न अत्रैव भवति अस्मिन्नेव भवति अत्रैव भवन्ति वा तर्हि एतानि कुत्र एतत् नष्टं तर्हि तदपि तेजः नष्टं भवति वा नष्टं भवति कथं वक्तव्यम् इति न ज्ञायते किन्तु एकं समाधानम् अस्मदीयैः उक्तं कुत्र इत्युक्ते आकाशे शब्दः सर्वोऽपि कुत्र तिष्ठति आकाशे एव तिष्ठति तस्य नामापि कल्पितं भवति मेघः इति एकः कल्पितः तत्र मेघे जलम् अस्ति जलस्य अत्र मेघः न तन्मेघः धर्ममेघः अन्यः एकः एवं अन्यदपि पदमत्र न श्रूयते गूगल् इति पदं शब्दं सत्यं गूगल् इति एंड्राइड नाम ड्रा नकृतम् एंड्राइड इतोपि ड्रा करणीयम् एवं तद्वा गूगल् इति वा वदन्ति खलु गूगल् वा एंड्राइड वा अथवा यत्किञ्चित् उच्यतां तत्सर्वम् आकाशमेव अतएव गूगल् इत्यस्य मूलं पदं किं जानन्ति वा गोकुलम् गौः इत्युक्ते शब्दः भवदत्त ज्योतिरपि गोशब्दस्य अर्थः गौः इत्युक्ते गोकुलम् गौः इत्युक्ते ज्ञानं गौः इत्युक्ते शब्दः गौः इत्युक्ते ध्वनिः गौः इत्युक्ते तेजः भवान् यद्यदुक्तवान् तत्सर्वमपि गोकुलं गोकुलं गवां नक्षत्राणां कुलमिति कृत्वा गोकुलम् आकाशम् शब्दानां निरन्तरं सञ्चारः भवति इदानीं वयं यत् वदामः तत्र किञ्चित् कालं रक्षितं भवति किन्तु एतत् सर्वं कुत्रचित् गच्छति कुत्रचित् कदाचित् कस्यचित् बुद्धौ पुनः आगच्छति कथं सम्बन्धः इति वयं न जानीमः अत्रापि शब्दसम्बन्धं वयं न जानीमः भावं कथं भावेन शब्दो वा विना भावं शब्दः भवति भावः विना भावं शब्दः वा भावेन शब्दो वा प्रथमं भावः मनसि आगच्छति तदेव मनसि अविद्यमानः आगच्छति वा विद्यमानः आगच्छति भावः इदानीं भोक्तव्यमिति आलोचनं भवति समयः न जातः इति कृत्वा न भुज्महे किन्तु भोक्तव्यमिति आलोचनं भवति कथं भवति किमर्थं तदालोचनं भवति उदरः सन्देशं प्रेषयति समयम् अनुसृत्य आलोचनं भवति वा बुभुक्षामनुसृत्य आलोचनं बुभुक्षा इति पदार्थो वा
बुभुक्षा इत्युक्ते भोक्तुम् इच्छा। इच्छा नाम कः सः? एकं वस्तु अस्ति वा अन्तः? बुभुक्षा इति भावयेत्। बुभुक्षा न भवति तर्हि, इच्छा न भवति तर्हि, पिपासा इति वर्तते, पातुम् इच्छा। पातुम् इच्छा इत्युक्ते भावो वा? अतः एतादृशभावं वयं स्वीकृत्य वयं चिन्तयामः। एतादृशं भावं स्वीकृत्य वयं चिन्तयामः किमेतत्? एतत् सर्वम् अस्माकं पूर्वजानाम् आकाशमेव। आकाशशरीरं ब्रह्म। आकाशमेव शरीररूपेण, यथा अस्माकं शरीरम्, एतत् शरीरं दृष्ट्वा, एतत् शरीरम् आधारीकृत्य वयं ब्रह्म जानीमः, आत्मानं जानीमः। एवमेव परात्मानं परमात्मानमपि एवमेव जानीमः। अस्माकं शरीरे लघु रिक्तता अस्ति, तद् अस्माकम् आकाशः। भगवतः किञ्चित् रिक्तता अस्ति, भगवतः शरीरे किञ्चित् रिक्तता अस्ति। सा रिक्तता एषा सर्वापि भगवतः रिक्तता। वयम् अस्माकं रिक्ततया भगवतः रिक्ततां विनाशयामः। अवगतं वा? किञ्चित् समयः अन्यत्र गतः। विरामं किञ्चित् इतोपि 5-10 निमेषेषु पूर्णघण्टा न अभवत्, अतः अभवत् वा घण्टा? इदानीं द्वादशघण्टा भवतु। 5 निमेषेषु पूरयामि। एतत् सर्वमहम् असन्दर्भम् उक्तवान् इति न चिन्तयतु। एतदेव भारते महाभारतम् इत्युक्ते ग्रन्थरूपमहाभारतमेकं, भारतीयानां चिन्तनरूपमहाभारतमेकम्। अहं भारतीयानां चिन्तनरूपं विषयम् उक्तवान्। शब्दः कः, परिशोधनं किं, कुतः आगतं, भवन्तः के, वयं के इत्यादिकं परिचयः आरभ्य सर्वमपि चिन्तनमेव भवति। एतत् चिन्तनस्य निरन्तरं रक्षणं कर्तव्यम्। महर्षीणां चिन्तनं रक्षणीयम्, अस्माकं चिन्तनं रक्षणीयम्। एवं तत् चिन्तनम् एव वेदः इत्युच्यते। वेदशब्दः वेद्यते अनेनेति वेदः। केषाञ्चन शब्दानां समूहः। ऋषयः सर्वेपि एवं विदितवन्तः, दृष्टवन्तः, अनुभूतवन्तः, अर्पितवन्तः। यज्ञातं तत् दर्शितवन्तः, यज्ञातं तत् स्थापितवन्तः, यज्ञातं तत् श्रावितवन्तः। तस्मिन् ऋषौ अत्यन्तं भक्ति श्रद्धा युताः अन्ये श्रद्धया स्वीकृतवन्तः। पुनः कंठस्थीकरणार्थं द्वित्रिवारं वचनं नास्ति। मनः एकाग्रम् अस्ति तर्हि चलनचित्रगानम् एकवारं श्रुत्वा अनुगायति वा न? एवमेव एकवारमेव श्रुत्वा वयं स्मर्तुं शक्नुमः। 10 वारं तत्र अस्ति इति बालकाः अमायकतया कण्ठस्थं कुर्वन्ति। तत्र अस्ति इति अर्थं जानीमः तर्हि तत्र अस्ति इति कण्ठस्थं कर्तव्यं वा? अर्थः कः इति न ज्ञात्वा तत्र अस्ति इति कण्ठस्थीकरणेन यथा वृथा कालः भवति
तथा एव ऋषीणां विज्ञानं वयं सावधानेन स्वीकुर्मः तर्हि अस्माकं सर्वेषामपि महाभारते स्थितमेव भवति। भारतीयं विज्ञानं तादृशं वेदाः पुराणानि इतिहासाः एतेव मुख्यशः। तत्रापि वेदव्यासः भगवान् पूर्वम् एक एव वेदः आसीत्। अत्र महाभारते उच्यते एक एव वेदः आसीत्। सः वेदः एक एव वेदः आसीत्। कृतयुगे एक एव वेदः, त्रेतायुगे अपि एक एव वेदः, द्वापरयुगे वेदाः चतुर्विधाः जाताः। कृतं नाम युगम् इति भारते महाभारते वनपर्वणि तीर्थयात्रापर्वणि वर्तते। वयम् इदानीं पठन्तः स्मः। कृतत्रेता द्वापर कलियुगानां वर्णनं करोति। वायुः मुख्यदेवता, मुख्यप्राणः इति उच्यते आञ्जनेयस्वामी। भीमः श्रोता, आञ्जनेयः वक्ता। अत्र अस्माकं मध्वसिद्धान्तं सर्वमपि अत्र प्रतिपादितवन्तः महाभारते। अतः अत्र पूर्वं वायुरागतः। वायुविषयेपि परिशोधनम् अत्र अस्ति, अहं वदामि अनन्तरम्। अत्र युगानां विषयम् आञ्जनेयं हनुमन्तं भीमः पृष्टवान्। तस्य पुच्छमपि चालयितुं न शक्यते भीमः। हनुमतः पुच्छमपि चालयितुं न शक्यते। अतः तस्य आश्चर्यं जातं। तदनन्तरम् अनुग्रहं कृतवान्। तदानीं पृष्टवान्, भवान् लङ्कानगरे एकम् अस्ति खलु, रूपं भवतः विचित्रं रूपं, बहु उन्नतं रूपं, तत् दर्शयति। सः कालः अन्यः, इदानीं कालः अन्यः इति कालस्य विषये भेदः भवति इति आञ्जनेयः उक्तवान्। तत्र कृतं त्रेता द्वापरः कलिः इति भेदाः सन्ति। कृतम् इत्युक्ते कर्तव्यं नास्ति। इदानीं ममापि प्रथमभागे भारतं वक्तव्यं नास्ति, भारतम् अभवत्। महाभारतं वक्तव्यं नास्ति, महाभारतम् उक्तम्। यद्यदस्माभिः एतावत्पर्यन्तं चिन्तितं तत्सर्वं महाभारते अस्ति इति अत्र विरामं स्वीकुर्मः। Let us not take a break for guidance. Please serve the guidance. 5 minutes. अस्यापि यन्त्रस्यापि मनः स्थगयितुं